हरि ओं गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां भिषजय भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ओं श्रीगुरुभ्यो नमः। हरि ओं गणानां त्वा गणपादिज्ञो हवामहे प्रियाणां त्वा प्रियपादिज्ञो हवामहे निधीनां त्वा निधिपतिज्ञो हवामहे वसो मम प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी दादातु नः अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुज्ञो सरस्वतीज्ञो सवितारं च भाजनं पावका नः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधिया वासुः। ॐ अश्वस्तु परोगो मृगस्ते प्राजापत्या कृष्णग्रीवाग्नेयोर्राटे पुरस्तात् सारस्वती मेषधस्ताद्धन्वोः आश्विना अधोरामो बाह्वो सौम्या पौष्णस्यामो नाभ्याज्ञो सौर्ययामौ श्वेतश्च कृष्णश्च पार्श्वयोः त्वाष्ट्रौलो मसशक्त्यौ शक्त्योर्वा आयव्यश्वेतः पुच्छ इन्द्राय स्वपस्याय वेहद्वैष्णवो वामनः रोहितो धूम्ररोहितः कर्कन्धो रोहितस्थे सौम्या बभ्रुरारुणबभ्रुस्वगा बभ्रुस्ते वारुणाः शितिरन्ध्रोऽन्यतः शितिरन्ध्रः समन्तशीतिरन्ध्रस्ते सावित्रा शीतबाहुरन्यतः समन्तशीतिबाहुस्ते बृहस्पत्याः पृषाति क्षुद्रप्रोषते स्थूलप्रोषते तामयीत्रावरुण्याः शुद्धवालः सर्वशुद्धवालो मणिवालस्ताश्विनाः स्येदस्येदाक्षोरुणस्ते रुद्राय पशुपताय कर्णायामाः अवलिप्ता रौद्रानभो रूपाः पार्जन्याः पृष्णिस्तिरश्चीना पृष्णिरोर्ध्वपृष्णिस्ते मारुताः फल्गुर्लोहितोर्नेपालक्षीताः सारस्वत्याः प्लेहाकर्णशुण्ठाकर्णोऽध्यालोहकर्णस्ते त्वाष्ट्राः कृष्णग्रीवस्यतिकच्छोऽञ्जिसक्तस्त ऐन्द्राग्नाः कृष्णाञ्जिरल्पाञ्जिर्महाञ्जिस्त ऊजस्याः शिल्पा वैश्वदेव्यो रोहिण्यस्त्रिवायो वाचे विज्ञाता अदित्यै सर्वोपाधात्रे वत्सधर्यो देवानां पत्नीभ्यः कृष्णग्रीव आग्नेयास्येतिभ्रवो वसूनाज्ञो रोहिता रुद्राणां श्वेता आवरोकिना आदित्यानान्नभो रूपाः पार्जन्याः उन्नतरोषभो वा मनस्त ऐन्द्रा वैष्णवा उन्नतसीतबाहु सीतिपृष्ठस्ता ऐन्द्रा बृहस्पत्याः शुकारूपा वाजिनाः कल्माषा अग्निमारुता श्यामाः पौष्णाः एता ऐन्द्राग्ना द्विरूपा अग्निशोमीया वामना नड्वाः आज्ञा वैष्णवाः वशामयीत्रा वरुण्योऽन्यता एन्यो मैत्रियाः कृष्णग्रीवा आग्नेया बभ्रवः सौम्या श्वेता वायव्या अविज्ञाता अदित्यै सर्वोपाधात्रे वत्सधर्यो देवानां पत्नीभ्यः कृष्णा भौमा धूम्रा आन्तरिक्षा बृहन्तो दिव्याः शबला वैद्युता सिद्ध्मास्तारकाः धूम्रान् वासन्ताया लाभते श्वेतान् ग्रीष्माय कृष्णान् वर्षाभ्यो अरुणान् शरदे पृषातो हेमन्ताय पिशङ्गान् शिशिराय त्रिवायो गायत्र्यै पञ्चावयस्त्रिष्टुभेदित्यबाहो जगत्यै त्रिवत्सा अनुष्टुभे दुर्यवाः उष्णिः पष्टवाहो विराजा उच्छानो बृहत्या रोषभा ककुभे अनड्वाः पङ्क्त्यै धेनवोदिच्छन्दसे कृष्णग्रीवा आग्नेया बभ्रवः सौम्या उपध्वस्ताः सावित्रा वत्सधर्यः सारस्वत्यः श्यामा पौष्णाः पृष्णायो मारुता बाहुरूपा वैश्वदेवा वशाद्या वा पृथिवीयाः उक्ताः सञ्चरा एता ऐन्द्राग्नाः कृष्णा वा अरुणाः पृष्णायो मारुताः कायास्तु पराः अग्नयनीकवते प्रथमजाना लाभते मरुद्भ्यः सान्तपनेभ्यः सवात्यान् मरुद्भ्यो गृहमेदिभ्यो बष्कीहेन्द्रा बाहुरूपा वैश्वकर्मणा धूम्रा बभ्रुणीकाशा पितॄणाग्नो सोमावतां
बभ्रवो धूम्रणीकाशाः पितॄणां बर्हिषदां कृष्णा बभ्रणीकाशाः पितॄणामग्निस्वात्तानां कृष्णाः पृशन्तस्त्रय्यम्बकाः उक्ताः सञ्चरा एताः सुनासीरीयाः श्वेता वायव्याः श्वेताः सौर्याः वसन्ताय कपिञ्जालाना लाभते ग्रीष्माय कलविङ्कान् वर्षाभ्यस्तित्तिरीन् शरदेवर्तीकाः हेमन्ताय ककारान् शिशिराय विकाकरान् समुद्राय शिशुमाराना लाभते पर्जन्याय मण्डूकाः नद्भ्यो मत्स्यान् मित्राय कुलेपयान् वरुणाय नाक्रान् सोमाय अग्नोसाना लाभते वायवे बलाकाः इन्द्राग्निभ्या कृञ्चान् मित्राय मद्गोन्वरुणाय चक्रवाकान् अग्नये कुटरूना लाभते वनस्पतिभ्य उलूका अग्निशोमाभ्याञ्चाशान् अश्विभ्यां मयूरान् मित्रावरुणाभ्यां कपोतान् सोमाय लबाना लाभते त्वष्ट्रे कौलिकान् गोषादीर्देवानां पत्नीभ्यः कुलिका देवजामिभ्यो अग्नये गृहपातये पारुष्णान् अन्ये पारावाताना लाभते रात्र्यै पूराहुरात्रयो सन्धिभ्यो जतु मासेभ्यो दात्यौहान् संवत्सराय महतः सुपर्णान् भूम्या आकूना लाभतेऽन्तरिक्षाय पाङ्क्त्रान् दिवेकशान् दिग्भ्यो नाकुलान् बभ्रूकानवान्तरदिशाभ्यः वसुभ्यरस्याना लाभते रुद्रेभ्योर्रोनादित्येभ्योऽन्यङ्कोन् विश्वेभ्यो देवेभ्यः प्रसुतान् साध्येभ्यः कुलुङ्गान् ईशानाय परस्वतः लाभते मित्राय गौरान् वरुणाय महिषान् बृहस्पताय गवयाग्वस्त्वष्ट्र उष्ट्रान् प्रजापातये पुरुषान् हस्तिन आलाभते वाचे प्लुषीन् चक्षुषे मशकान् श्रोत्राय भृङ्गाः प्रजापातये च वायवे गो मृगो वरुणाय रण्यो मेषो यमाय कृष्णो मनुष्यराजाय मर्कटाः शार्दूलाय रोहिद्रोषभाय कवये क्षिप्रस्येनाय वर्तिका नीलङ्गो कृमिः समुद्राय शिशुमारो हिमवाते हस्ती मयुप्राजापत्य उलो हलिष्णो वृषदग्नोदस्ते धात्रे दिशां कङ्कोदुञ्छाग्नेयी कलविङ्को लोहिता हि पुष्करसादस्ते त्वाष्ट्रा वाचे कृञ्चाः सोमाय कुलुङ्गारण्यो नाकुलस्य काते पौष्णाक्रोष्टामायोरेन्द्रस्य गौरमृगः विद्वान्यङ्कुः कटस्तेनो मत्यै प्रतिश्रुत्कायै चक्रवाकः सौरीबलाकाचार्यस्त्रोजयस्याण्डाघस्ते मैत्राः सरस्वत्यै सारिः पुरुषवाक्स्वाविद्भूमि शार्दूलो मृगः पृदाकुस्ते मन्यवे सरस्वते स्वगः पुरुषवाक् स्वपर्णः पाजन्य आतिर्वाहसो दर्वी दाते वायवे बृहस्पताये वाजस्पताये पैङ्गराजो लजान्तरिक्षः प्लवो मद्युर्मत्स्यस्तेनादिपतये द्यावा पृथिवी यः कूर्मः पुरुषमृगश्चन्द्रमासो गोधाकालाकादार्वाघाटस्ते वनस्पतीनां कुर्गवाकुः सावित्रो अग्नोऽसो वादस्य नाक्रोमकारकुलेभयस्ते कूपारस्य हृजैशल्याकः हरिः ओम्।